हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयङ्गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं सृजन् देवीमुपह्वजे श्रीर्मा देवी दुषतां कांसोऽस्मृतां हिरण्यप्राकारामार्द्रां ज्वलन्तीं दृप्तां दर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहापह्वजे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं सृजन् लोके देवजुष्टामुदाराम् तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेनश्चतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु माजान्तराजाश्च बाह्यः लक्ष्मीः उपैतुमान् देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्तिवासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिवसवृद्धिं च सर्वान्निर्णुत मे गृहात् गन्धद्वारान्दुराधरुषां नित्यपुष्टाङ्गरीषिणीं ईश्वरीं सर्वभूतानां तामिहावह्वये सृजं मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीसृजतां यशः कर्दमेन प्रजाभूता मयि सम्भवकर्तमा श्रियं वासज मे कुले मातरं पद्ममालिनीम् आपस्रजन्तु स्निग्धानचिक्लीतवस मे गृहे निच देवीं मातरं श्रियं वासज मे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यःकरिणीं यष्टिं पिङ्गळां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देजं पुरुषानहं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तु ते। ओं ह्रीं श्रीं क्लीं सौः ओं नमो भगवते श्रीराजमातङ्गीश्वरी सर्वजनमनोहरिणि सर्वमुखरञ्जनि क्लीं ह्रीं श्रीं सर्वराजवसङ्करि सर्वस्त्रीपुरुषवसङ्करि सर्वदुष्टमृगवसङ्करि सर्वसत्त्ववसङ्करि सर्वलोकवसङ्करि अभीष्टं मे सर्वजनमे वशमानः स्वाहा स क्लीं ऐं श्रीं ह्रीं ऐं ओं शान्तिः शान्तिः शान्तिः।